प्रियप्रेक्षकाः अत्र मेल्पत्तूर् नारायणभट्टदिरिपादेन विरचितात् श्रीमन्नारायणीयात् भक्तिप्रार्थना इति तृतीयदशकात् समुद्धृतः अष्टमः श्लोकः। प्रभूताधिव्याधिप्रसभचलिते मामगहृदि त्वदीयं तद्रूपं परमरसचिद्रूपम् उदीयात् उदञ्जन् रोमाञ्जो गलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडापरिभवान्। अथ श्लोकस्य पदच्छेदः। प्रबोधाधिव्याधिप्रसभजलिते मामकहृदि त्वदीयं तद् रूपं परमरसचिद्रूपम् उदीयात् उदञ्जन् रोमाञ्जः गलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडापरिभवान्। अथ श्लोकस्य अस्य अन्वयः। प्रबोधादिव्याधिप्रसभजलिते मामकहृदि परमरसचिद्रूपं त्वदीयं तद् रूपम् उदीयात् उदञ्जन् रोमाञ्जः गलितबहुहर्षाश्रुनिवहः दुरुपशमपीडापरिभवान् यथावत् विस्मर्यासम्। अथ श्लोकस्य अस्य सारांशः। बहुतर आधिव्याधिभ्यां चाञ्चल्यमाने मम हृदि चिदानन्दैकरूपरसं भवतः दिव्यस्वरूपं प्रकाशयतु। भवद्दर्शनात् रोमाञ्चितम् आनन्द अश्रूंषि धारयन् च मम अशमिततापान् विस्मर्तुं सम्भवेत्। धन्यवादः।